समर्थयति यज्ञो वै कार्त्यम् यज्ञेनैवैनकम् समर्थयति दर्भमयम् परिधापयति पवित्रम् वै दर्भाः पुरात्येवैनम् वाजम् वा एषोपरुरुत्सते यो वा जपेयेन यजते ओषधयः खलु वै वाजः यद्दर्भमयम् परिधापयति वाजस्यावरुध्यै जायये सुभोरोहावेद्याः पत्न्या एवैष यज्ञस्यान्वारम्भो नवच्छिद्यै सप्तदशारत्नर्योपो भवति सप्तदश प्रजापतिः प्रजापतेरात्यै तूपरश्चतुरश्रिर्भवति गौधूमम् च शालम् न वा एते व्रीहयो नयमाः यद्गोधूमाः एवमिव हि प्रजापतिः समृद्ध्यै अथो अमुमेवास्मै लोकमन्नवन्तम् करोति वासोभिर्वेष्टयति एष वै यजमानः यद्यूपः सर्वदेवत्यम् वासः सर्वाभिरेवैनम् देवताभिः समर्थयति अथो आक्रमणमेव तत्सेदम् यजमानः कुरुते सुवर्गस्य लोकस्य समष्ट्यै द्वादश वाजप्रसवीयानि जुहोति द्वादश मासाः संवत्सरः संवत्सरमेव प्रीणाति अथो संवत्सरमेवास्मादुपदधाति सुवर्गस्य लोकस्य समष्ट्यै दशभिः कल्पैरोहति नवमै पुरुषे प्राणाः नाभिर्दशमी प्राणानेव यथा स्थानम् कल्पयित्वा सुवर्गम् लोकमेति एतावद्वै पुरुषस्य स्वम् यावत् प्राणाः यावदेवास्यास्ति तेन सह सुवर्गम् लोकमेति सुवर्देवागम् अगन्मेत्याह सुवर्गमेव लोकमेति अमृता भूमेत्याह अमृतमिव हि सुवर्गो लोकः प्रजापते प्रजा अभूमेत्याह प्राजापत्यो वा अयम् लोकः अस्मादेव तेन लोकान्नैति समहम् प्रजया सम्मया प्रजेत्याह आशिषमेवैतामाशास्ते आसपुटैर्घ्नन्ति अन्नम् वा इयम् अन्नाद्येनैवैनकम् समर्थयन्ति ऊषैर्घ्नन्ति एते हि साक्षादन्नम् यदूषाः साक्षादेवैनमन्नाद्येन समर्थयन्ति पुरस्तात् प्रत्यञ्चम् घ्नन्ति पुरस्ताद्धिप्रतीचीनमन्नमद्यते शीर्षतो घ्नन्ति शीर्षतो ह्यन्नमद्यते दिग्भ्यो घ्नन्ति दिग्भ्य एवास्मा अन्नाद्यमवरुन्धते ईश्वरो वा एष पराम् प्रदघः यो योपगुंरोहति हिरण्यमध्यवरोहति अमृतम् वै हिरण्यम् अमृतगुम् सुवर्गो लोकः अमृत एव सुवर्गे लोके प्रतिष्ठति शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति पुष्ट्यैवा एतद्रूपम् यदजा
संवत्सरस्यान्यान् पशून् परिप्रजायते हस्ताजिनमध्यवरोहति पुष्ट्यामेव प्रजनने प्रतितिष्ठति सप्तान्न होमान् जुहोति सप्त वा अन्नानि यावन्त्येवान्नानि तान्येवावरुन्धे सप्तग्राम्या ओषधयः सप्तारण्याः उभयीषामवरुध्यै अन्नस्यान्नस्य जुहोति अन्नस्यान्नस्यावरुध्यै यद्वादपेजयाज्यनवरुद्धस्याश्नीयात् अवरुद्धेन व्युद्धेत सर्वस्य समपदाय जुहोति अनवरुद्धस्यावरुध्यै औदुम्बरेण स्रुवेण जुहोति ऊर्ध्वा अन्नमुदुम्बरः ऊर्ज एवान्नाद्यस्यावरुध्यै देवस्य सवितुः प्रसवयित्याह सवितप्रसूत एवैनम् ब्रह्मणा देवताभिरभिषिञ्चति अन्नस्यान्नस्याभिषिञ्चति अन्नस्यान्नस्यावरुध्यै पुरस्तात् प्रत्यञ्चमभिषिञ्चति पुरस्ताद्धिप्रतीचीनमन्नमद्यते शीर्षतोऽभिषिञ्चति शीर्षतो ह्यन्नमद्यते आमुखादन्नवस्रावयति मुखत एवास्मा अन्नाद्यम् दधाति अग्ने स्वासाम्राज्येनाभिषिञ्चामीत्याह एष वा अग्नेः सवः तेनैवैनमभिषिञ्चति इन्द्रस्य त्वा साम्राज्येनाभिषिञ्चामीत्याह इन्द्रियमेवास्मिन्नेतेन दधाति बृहस्पतेः स्वा साम्राज्येनाभिषिञ्चामीत्याह ब्रह्म वै देवानाम् बृहस्पतिः ब्रह्मणैवैनमभिषिञ्चति सोमग्रहागश्च वदानीयानि सर्पिभ्य उपहरन्ति अमुमेव तैर्लोकमन्नवन्तम् करोति सुराग्रहागश्च नवदानीयानि च वाजसद्भ्यः इममेव तैर्लोकमन्नवन्तम् करोति अथो उभयीष्वेवाभिषिच्यते विमाथम् कुर्वते वाजसृतः इन्द्रियस्यावरुध्यै अनिरुक्ताभिप्रातः सवने स्तुवते अनिरुक्तः प्रजापतिः प्रजापतेराप्यैः वाजवतीभिर्माध्यम् दिने अन्नम् वै वाजः अन्नमेवावरुन्धे शिबिविष्टवतीभिस्तृतीयसवने यज्ञो वै विष्णुः पशवः शिबिः यज्ञ एव पशुषु प्रतितिष्ठति बृहदन्त्यम् भवति अन्तमेवैनग्श्रियै गमयति वृषदन्त्रेत्याह प्रजा वै दृढ प्रजानामेवैतेन सूयते दृषदमित्याह वनस्पतयो वै दृ वनस्पतीनामेवैतेन सूयते भुवनसदमित्याह यदा वै वसीयान् भवति भुवनमगन्निति वै तमाहुः भुवनमेवैतेन गच्छति अप्सुषदन्ताघृतसदमित्याह अपामेवैतेन घृतस्य सूयते व्योमसदमित्याह यदा वै वसीयान् भवति व्योमागन्निति वै तमाहुः व्योमैवैतेन गच्छति पृथिविषदन्तान्तरिक्षसदमित्याह येषामेवैतेन लोकानागुम् सूयते तस्मात् वाजपेयजातीन कञ्चन प्रत्यवरोहति अपि वहि देवतानागुम् सूयते नाकसदमित्याह यदा वै वसीयान् भवति नाकमगन्निति वै तमाहुः
नाकमेवैतेन गच्छति ये ग्रहाः पञ्चजनीना इत्याह पञ्चजनानामेवैतेन सूयते अपागुम् रसमुद्वयसमित्याह अपामेवैतेन रसस्य सूयते सूर्यरश्मिकम् समाभृतमित्याह सशक्रत्वाय इन्द्रो वृत्रमहत्वा असुरान् पराभाव्य सोमाभास्याम् प्रत्यागच्छत् ते पितरः पूर्वेद्युरागच्छन् पितरेण यज्ञो गच्छत् तम् देवाः पुनरयाचन्त तमेभ्यो न पुनरददुः ते ब्रुवन् वरम् वृणामहे अथः पुनर्दास्यामः अस्मभ्यमेव पूर्वेद्युः क्रियाता इति तमेभ्यः पुनरददुः तस्मात् पितृभ्यः पूर्वेद्युः क्रियते यत्पितृभ्यः पूर्वेद्युः करोति पितृभ्य एव तद्यज्ञम् निष्क्रियगजमानः प्रदनुते सोमाय पितृपीठाय स्वधानमयित्याह पितुरेवाधिसोमपीठमवरुन्धे न हि पिता प्रमीयमान आहैष सोमपीठ इति इन्द्रियम् वै सोमपीठः इन्द्रियमेव सोमपीठमवरुन्धे तेनेन्द्रियेण द्वितीयान् जायामभ्यश्नुते एतद्वै ब्राह्मणम् पुरावादश्रवसा विदामक्रन् तस्मात् ते द्वे द्वे जाये अभ्याक्षत य एवम् वेद अभिद्वितीयान् जायामश्नुते आत्मये गव्यवाहनाय स्वधानमयित्याह य एव पितॄणामग्निः तम् प्रीणाति तिस्र आहुतिर्जुहोति त्रीर्निदधाति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतूनेव प्रीणाति तूष्णीम् मेक्षणमादधाति अस्ति बाहि षष्ठऋतुर्नवा देवान् वै पितॄन् प्रीतान् मनुष्याः पितरो न प्रविपते तिस्र आहुतिर्जुहोति त्रीर्निदधाति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतवः खलु वै देवाः पितरः ऋतूनेव देवान् पितॄन् प्रीणाति तान् प्रीतान् मनुष्याः पितरो न प्रविपते सकृदाच्छिन्नम् बलिर्भवति सकृदि बहि पितरः त्रीर्निदधाति तृतीयेवायो लोके पितरः तानेव प्रीणाति परामावर्तते ह्रीवाहि पितरः ओष्मणो व्यावृत उपास्ते ऊष्मभागाहि पितरः ब्रह्मवादिनो वदन्ति प्राश्यामिति यत्प्राश्नीयात् जन्यमन्नमद्यात् प्रमायुकस्यात् यन्न प्राश्नीयात् अहनिस्यात् पितृभ्यावृष्येत अवघ्रेयमेव तन्नेव प्राशितन्नेवाप्राशितम् वीरम् वा वै पितरः प्रयन्तो हरन्ति वीरम् वा ददति दशाच्छिनत्ति हरणभागा हि पितरः पितॄनेव निरवदयते उत्तर आयुषि लोमछिन्दीत पितॄणागत्येतर्हि नेदीयः नमस्करोति नमस्कारो हि पितॄणाम् नमो वः पितरो रसाय नमो वः पितरः शुष्माय नमो वः पितरो जीवाय नमो वः पितरः स्वधायैः नमो वः पितरो मन्यवे नमो वः पितरो घोराय पितरो नमो वः
य एतस्मिल्लोके स्थ कृष्णागस्तेनो येऽस्मिल्लोके मान्तेनो य एतस्मिल्लोके स्थ यूयम् तेषाम् वसिष्ठा भूयास्त येऽस्मिल्लोके अहम् तेषाम् वसिष्ठो भूयासमित्याह वसिष्ठः समानानाम् भवति य एवम् विद्वान् पितृभ्यः करोति एष वै मनुष्याणाम् यज्ञः देवानाम् वा इतरे यज्ञाः तेन वा एतत्पितृलोके चरति यत्पितृभ्यः करोति स ईश्वरः प्रमेतोः प्राजापत्ययश्च पुनरैति यज्ञो वै प्रजापतिः यज्ञेनैव सह पुनरैति न प्रमायुगो भवति पितृलोके वा एतद्यजमानश्चरति यत्पितृभ्यः करोति स ईश्वर आत्मिमार्तोः प्रजापतिस्त्वा वैनन्तत उन्नेतुमर्हतीत्याहुः यत्प्राजापत्ययच्च पुनरैति प्रजापतिरेवैनन्तत उन्नयति नात्तिमाच्छति यजमानः उभयेव एते प्रजापतेरध्यसृज्यन्त देवाश्चासुराश्च तान्न व्यजानात् इमेऽन्य इति स देवानपुंसूनकरोत् तानभ्यशनोत् तान् पवित्रेणापुनात् तान् परस्तात् पवित्रस्य व्यगह्णात् ते ग्रह अभवन् तद्ग्रहाणाम् ग्रहत्वम् देवता वा एताविजमानस्य गृहे विक्यन्ते यद्ग्रहाः विदुरेणम् देवाः यस्यैवम् विदुष एते ग्रहा गृह्यन्ते एषा वै सोमस्याहुतिः यदुपापुंसुः सोमेन देवागस्तर्पयामीति खलु वै सोमेन यजते यदुपापुंसम् जुहोति सोमेनैव तद्देवागस्तर्पयति यद्ग्रहान् जुहोति देवा एव तद्देवान् गच्छन्ति यच्च वसान् जुहोति तेनैवानुरूपेण यजमानः सुवर्गम् लोकमेति किन्वेतदग्र आसीदित्याहुः यत्पात्राणीति इयम् वा एतदग्र आसीत् मृण्मयानि वा एतान्यासन् तैर्देवानव्यावृतमगच्छन् त एतानि दारुमयानि पात्राण्यपश्यन् तान्यकुर्वत तैर्वैते व्यावृतमगच्छन् यद्दारुमयानि पात्राणि भवन्ति यावृतमेव तैर्यजमानो गच्छति यानि दारुमयानि पात्राणि भवन्ति अमुमेव तैर्लोकमभिजयति यानि मृण्मयानि इममेव तैर्लोकमभिजयति ब्रह्मवादिनो वदन्ति काश्चतस्रस्थालीर्वायव्याः सोमग्रहणीरिति देवा वै वृष्णिमधुक्रन् तस्या एते स्तना आसन् इयम् वै वृष्णिः तामादित्या आदित्यस्थाल्या चतुष्पदः पशूनदुःक्रन् यदादित्यस्थाली भवति चतुष्पद एव तया पशून यजमान इमान् दुहे तामिन्द्रवुक्ष्यस्थाल्येन्द्रियमदुहत् यदुक्ष्यस्थाली भवति इन्द्रियमेव तया यजमान इमान् दुहे ताम् विश्वे देवा आग्रयणस्थाल्योर्जमदुःक्रन् यदाग्रयणस्थाली भवति ऊर्जमेव तया यजमान इमान् दुहे ताम् मनुष्या ध्रुवस्थाल्यायुरदुःक्रन्
यद्ध्रुवस्थाने भवति आयुरेव तया यजमान इमान् दुहे स्थाल्या गृह्णाति वायव्येन जुहोति तस्मादन्येन पात्रेण पशून् दुहन्ति अन्येन प्रतिगृह्णन्ति अथो व्यावृतमेव तद्यजमानो गच्छति युवकम् सुराममश्विना नमुचा वा सुरे स च विपिपाना शुभस्पति इन्द्रम् कर्म स्वावतम् पुत्रमिव पितरावश्विनोभा इन्द्रावतम् कर्मणा दकुंसनाभिः यत्सुनामम् व्यपिपश्यचीभिः सरस्वती त्वामघवन्नभीष्णात् आहाव्यग्ने हविरास्येते सुचीवधृतम् चमो इव सोमः वाजसनिगो रयिमस्मे सुवीरम् प्रशस्तम् देहि यशसम् बृहन्तम् यस्मिन्नश्वासऋषभास उक्षणः वशामेषा अवसृष्टा स आहुताः क्षीरालपे सोमपृष्ठाय वेधसे ऋतामतिम् जनयचारुमग्नये नानाहिवान् देवहितपुंसतोमितम् मासपुंसक्षाथान् परमे व्योमन् सुरात्मसि सुष्मिनी सोमयेषः मामाहिगुंसे स्वायोनिमाभिशन् यदत्र शिष्टको रसिनः सुतस्य यदिन्द्रो अपि गच्छतीभिः अहम् तदस्य मनसा शिवेन सोमको राजानमिह भक्षयामि द्वे श्रुती अशणवम् पितॄणाम् अहम् देवानामुतमर्त्यानाम् ताभ्यामिदम् विश्वम् भुवनगुंसमेति अन्तरा पूर्वमपरम् च केतुम् यस्ते देववरुणगायत्र छन्दाः पाशः तन्तयेतेनावयजे यस्ते देववरुणद्रष्टुच्छन्दाः पाशः तन्तयेतेनावयजे यस्ते देववरुणजगति छन्दाः पाशः तन्तयेतेनावयजे सोमो वा एतस्य राज्यमादत्ते यो राजा सन् राज्यो वा सोमेन गजते देवसुवामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुंसवाः तयेवास्मै सवान् प्रयच्छन्ति तयेनम् पुनः सुवन्ते राज्याय देवसूराजा भवति उदस्थाद्देव्यतिर्विश्वरूपी आयुर्यज्ञपदावधात् इन्द्राय गणपति भागम् मित्राय वरुणाय च इयम् वा अग्निहोत्री इयम् वा एतस्य निषीदति यस्याग्निहोत्री निषीदति तामुत्थापयेत् उदस्था देव्यदितिरिति इयम् वै देव्यदितिः इमामेवास्मा उत्थापयति आयुर्यज्ञपदावधादित्याः आयुरेवास्मिन् दधाति इन्द्राय गणपति भागम् मित्राय वरुणाय चेत्याः यथा यजुरेवैतत् अवर्तिम् वा एषैतस्य पात्मानम् प्रदिख्याय निषीदति यस्याग्निहोत्र्युपसृष्टा निषीदति तान् दुग्ध्वा ब्राह्मणाय दद्यात् यस्यान्नन्नाद्यात् अवर्तिमेवास्मिन् पाप्मानम् प्रतिमुञ्चति दुग्ध्वा ददाति नद्यदृष्टा दक्षिणा दीयते पृथिवीम् वा एतस्य पयः प्रविशति यस्याग्निहोत्रम् दुह्यमानव्यस्कन्दति यदद्यदुग्धम् पृथिवीमसक्त यदोषधीरप्यसरद्यदापः पयो गृहेषु पयो अग्नियासो
पयो वत्सेषु पयो अस्तु तन्मयीत्याह पय एवात्मन् गृहेषु पशुषु धत्ते अप उपसृजति अद्भिरेवैनदाप्नोति यो वै यज्ञस्यार्तेनानात्तगं सगं सृजति उभे वै ते तह्यार्क्षतः आर्क्षति खलु वा एतदग्निहोत्रम् यद्दुह्यमानग्स्कन्दति यदभिदुह्यात् आर्तेनानात्तै यज्ञस्य सगं सृजेत् तदेव यादृक्कीदृक्सहोतव्यम् अथान्यान् दुग्ध्वा पुनरुहोतव्यम् अनार्तेनैवार्तै यज्ञस्य निष्करोति यद्युद्धृतस्य स्कन्दे यत्ततो हत्वा पुनरेयात् यज्ञम् विच्छिन्द्यात् यत्र स्कन्देत् तन्निषद्य पुनर्गृह्णीयात् यत्रैव स्कन्दति तद एवैनत्पुनर्गृह्णाति तदेव यादृक्कीदृक्सहोतव्यम् अथान्यान् दुग्ध्वा पुनरुहोतव्यम् अनार्तेनैवार्तै यज्ञस्य निष्करोति विवा एतस्य यज्ञश्छिद्यते यस्याग्निहोत्रे श्रितेष्वान्तरा धावति रुद्रः खलु वा एषः यदग्निः यद्गामन्मत्या वर्तयेत् रुद्राय पशूनपि दध्यात् अपशुर्यजमानः स्यात् यदपोन्मतिषिञ्चेत् अनाद्यमग्नेरापः अनाद्यमाभ्यामपि दध्यात् गार्हपत्यात् भस्मादाय इदम् विष्णुर्विचक्रमगिति वैष्णव्यच्चाहवनीयात् भगुंसयन्नुद्रवेत् यज्ञो वै विष्णुः यज्ञेनैव यज्ञगुं सन्तनोति भस्मना पदमपि भवति शान्त्यै निवा एतस्याहवनीयो गार्हपत्यम् कामयते निगार्हपत्य आहवनीयम् यस्याग्निमनुद्धृतगुं सूर्योऽभिनिम्रोचति दर्भेण हिरण्यम् प्रबध्य पुरस्ताद्धरेत् अथाग्निहोत्रम् यद्धिरण्यम् पुरस्ताद्धरति ज्योतिर्वै हिरण्यम् ज्योतिरेवैनम् पश्यन्नुद्धरति यदग्निम् पूर्वगम् हरत्यथाग्निहोत्रम् भागधेयेनैवैनम् प्रणयति ब्राह्मण आरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनम् देवताभिरुद्धरति अग्निहोत्रमुपसाद्यातमितो रासीत व्रतमेव हतमनुम् म्रियते अन्तम् वा एष आत्मनो गच्छति यस्ताम्यति अन्तमेष यज्ञस्य गच्छति यस्याग्निमनुद्धृतगुं सूर्योऽभिनिम्रोचति पुनः समन्यजुहोति अन्तेनैवान्तम् यज्ञस्य निष्करोति वरुणो वा एतस्य यज्ञम् गृह्णाति यस्याग्निमनुद्धृतगुं सूर्योऽभिनिम्रोचति वारुणम् चरन्निर्भवेत् तेनैव यज्ञम् निष्क्रीणीते निवा एतस्याहवनीयो गार्हपत्यम् कामयते निगार्हपत्य आहवनीयम् यस्याग्निमनुद्धृतगुं सूर्योऽभ्युदेति चतुर्गृहीतमाज्यम् पुरस्ताद्धरेत् अथाग्निहोत्रम् यदाज्यम् पुरस्ताद्धरति एतद्वा अग्नेः प्रियम् धाम यदाज्यम् प्रियेणैवैनम् धाम्ना समर्थयति
यदग्निम् पूर्वकम् हरत्यचाग्निहोत्रम् भागधेयेनैवैनम् प्रणयति ब्राह्मण आर्षेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनम् देवताभिरुद्धरति अराजीवा एतस्मै व्युच्छन्ते व्युच्छति यस्याग्निमनुद्धृतकम् सूर्योऽभ्युदेति उषाः केतुना जुषता यज्ञम् देवेभिरिन्वितम् देवेभ्यो मधुमत्तमग्रस्वाहेति प्रत्यङ्निषद्याज्येन जुहुयात् प्रतीचीमेवास्मै विवासयति अग्निहोत्रमुपसाद्यातमितो रासीत रथमेव हतमनुम्रियते अन्तम् वा एष आत्मनो गच्छति यस्ताम्यति अन्तमेष यज्ञस्य गच्छति यस्याग्निमनुद्धृतकम् सूर्योऽभ्युदेति पुनः समन्यजुहोति अन्तेनैवान्तम् यज्ञस्य निष्करोति मित्रो वा एतस्य यज्ञम् गृह्णाति यस्याग्निमनुद्धृतकम् सूर्योऽभ्युदेति मैत्रम् चरन् निर्वपेत् तेनैव यज्ञम् निष्क्रीणीते यस्याह वनीयेनुद्वाते गार्हपत्य उद्वायेत् यदाह वनीयमनुद्वाप्य गार्हपत्यम् मन्थेत् विच्छिन्द्यात् भ्रातृव्यमस्मै जनयेत् यद्वै यज्ञस्य वास्तव्यम् क्रियते तदनुरुद्रोपचरति यत्पूर्वमन्ववस्येत् वास्तव्यमग्निमुपासीत रुद्रोऽस्य पशून् घातुकः स्यात् आहवनीयमुद्वाप्य गार्हपत्यम् मन्थेत् इडः प्रथमञ्जज्ञे अग्निः स्वाद्यो नेरधिजातवेदाः स गायत्र्या त्रिष्टुभा जगत्या देवेभ्यो हव्यम् वहतु प्रजानन्निति छन्दोभिरेवैनग्स्वाद्यो नेः प्रजनयति गार्हपत्यम् मन्थति गार्हपत्यम् वा अन्वाहिताग्ने पशव उपतिष्ठन्ते स यदुद्वायति तदनु पशवोपक्रामन्ति विषेरय्यैरमस्व सहसेद्युम्नाय ऊर्जे पत्यायेत्याह पशवो वैरयिः पशूनेवास्मै रमयति सारस्वतो त्वोत्सौ समिन्धातामित्याह ऋक्सामे वै सारस्वतावत्सौ ऋक्सामाभ्यामेवैनगो समिन्धे सम्राडसि विराडसीत्याह रथन्तरम् वै सम्राट् बृहद्विराट् ताभ्यामेवैनगो समिन्धे वज्रो वै चक्रम् वज्रो वा एतस्य यज्ञम् विच्छिनत्ति यस्यानो वारथो वान्तराग्नीयाति आहवनीयमुद्वाप्य गार्हपत्यादुद्धरेत् यदग्ने पूर्वम् प्रभृतम् पदगंहिते सूर्यस्य रश्मीनन्वा तथा न तत्र रयिष्ठामनुसम्भरयितम् सन्नस्रजसु मत्या भाजपत्येति पूर्णेणैवास्य यज्ञेन यज्ञमनुसन्तनोति त्वमग्ने सप्रथा असीत्याह अग्निः सर्वा देवताः देवताभिरेव यज्ञगुम् सन्तनोति अग्नये पथिकृते पुरोडाशमष्टाकपालम् निर्वपेत् अग्निमेव पथिकृतग्स्वेन भागधेयेनोपधावति स एवैनै यज्ञियम् पन्थामपि नयति अनड्वान् दक्षिणा बहिह्येष समृद्ध्यै यस्य प्रातः स वने सोमोऽतिरिच्यते माध्यञ्जिनकम् सवनम् कामयमानोऽभ्यतिरिच्यते गौर्व
धयति मरुतामिति धयद्वतीषु कुर्वन्ति हिनस्ति वै सन्ध्यधीतम् सन्धेव खलु वा एतत् यत्सवनस्यातिरिच्यते यद्धयद्वतीषु कुर्वन्ति सन्धेः शान्त्यै गायत्रगो साम भवति पञ्चदश स्तोमः तेनैव प्रातः सवनान्नयन्ति मरुत्वतीषु कुर्वन्ति तेनैव माध्यन्ति सवनान्नयन्ति होतश्चमसमनोन्नयन्ते होतानुशपुंसति मध्यत एव यज्ञकम् समादधाति यस्य माध्यन्दिने सवने सोमोऽतिरिच्यते आदित्यम् तृतीयसवनम् कामयमानोऽभ्यतिरिच्यते गौरिवीतकम् साम भवति अतिरिक्तम् वै गौरिवीतम् अतिरिक्तम् यत्सवनस्यातिरिच्यते अतिरिक्तस्य शान्त्यै बन्महागुम् असि सूर्येति कुर्वन्ति यस्यैवादित्यस्य सवनस्य कामेनातिरिच्यते तेनैवैनम् कामेन समर्थयन्ति गौरिवीतकम् साम भवति तेनैव माध्यन्ति सवनान्नयन्ति सप्तदश स्तोमः तेनैव तृतीयसवनान्नयन्ति होतश्चमसमनोन्नयन्ते होतानुशपुंसति मध्यत एव यज्ञकम् समादधाति यस्य तृतीयसवने सोमोऽतिरिच्येत मुख्यम् कुर्वीत यस्योक्थेतिरिच्येत अधिरात्रम् कुर्वीत यस्यादिरात्रेतिरिच्यते तद्वै दुष्प्रज्ञानम् यजमानम् वा एतत्पशव आसाह्ययन्ति बृहत्साम भवति बृहद्वा इमान् लोकान् दाधार वार्हताः पशवः बृहदैवास्मै पशून् दाधार शिबिविष्टवतेषु कुर्वन्ति शिबिविष्टो वै देवानाम् पुष्टम् पुष्ट्यैवैनकम् समर्थयन्ति होतश्चमसमनोन्नयन्ते होतानुशपुंसति मध्यत एव यज्ञकम् समादधाति एकैको वै जनतायामिन्द्रः एकम् वा एताविन्द्रमभिसकुम् सुनुतः यौ द्वौ सकुम् सुनुतः प्रजापतिर्वा एष वितायते यद्यज्ञः तस्य ग्रावानोदन्ताः अन्यकरम् वा एते सकुंसन्वतोर्निर्भप्सति पूर्वेणोपसृत्या देवता विद्याहुः पूर्वोपसृतस्य वै श्रेयान् भवति एदिवन्त्याज्यानि भवन्त्यभिजित्यै मरुत्पदे प्रतिपदः मरुतो वै देवानामपराजितमायतनम् देवानामेवापराजित आयतने यतते उभे बृहद्रथन्तरे भवतः इयम् वावरथन्तरम् असौ बृहत् आभ्यामेवैनमन्तरेति वाचश्च मनसश्च प्राणाच्च पानाच्च दिवश्च पृथिव्याश्च सर्वस्माद्वित्ताद्वेद्यात् अभिवर्तो ब्रह्मसामम् भवति सुवर्गस्य लोकस्याभिवृत्यै अभिजिद्भवति सुवर्गस्य लोकस्याभिजित्यै विश्वजिद्भवति विश्वस्य जित्यैः यस्य भूयागुंसो यज्ञः क्रतव इत्याहुः स देवता वृङ्क्त इति यद्यग्निष्टोमः सोमः परस्तात् स्यात् उक्थ्यम् कुर्वीत यद्युक्थ्यः स्यात् अतिरात्रम् कुर्वीत यज्ञः क्रतुभिरेवास्य देवता वृङ्क्ते यो वै छन्दोभिरभिभवति स सकुंसन्वतोरभिभवति
संवेशायत्वोपवेशायत्वेत्याह छन्दागुंसि वै संवेश उपवेशः छन्दोभिरेवास्य छन्दागस्यभिभवति इष्टर्गो वा ऋत्विजामध्वर्युः इष्टर्गः खलु वै पूर्वोष्टुः क्षीयते प्राणापानो मृत्योर्मापातमित्याह प्राणापानयोरेव श्रयते प्राणापानौ मामाहासिष्टमित्याह नैनम् पुरायुषः प्राणापानौ जहितः आर्तिम् वा एते नियन्ति येषाम् दीक्षितानाम् प्रमीयते तय्यदपवर्जेयुः क्रूरकृतामिवैषाम् लोकस्यात् आहरदहेति ब्रूयात् तन्दक्षिणतो वेद्यै निधाय सर्पराज्ञया ऋग्भिस्कुयुः इयम् वै सर्पतो राज्ञी अस्या एवैनम् परिदधति व्यर्थन्तदित्याहुः यत्सुतमननुषस्तमिति होता प्रथमः प्राचीना वीतिमाज्जालीयम् परीयात् यानीरनुब्रुवन् सर्पराज्ञीनाम् कीर्तयेत् उभयोरेवैनम् लोकयोः परिदधति अथो ध्रुवन्त्येवैनम् अथोऽन्येवास्मै ध्रुवते त्रिः पर्यन्ति त्रय इमे लोकाः येभ्य एवैनम् लोकेभ्यो ध्रुवते त्रिः पुनः पर्यन्ति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतुभिरेवैनम् ध्रुवते अग्न आयुगुंषिपवस इति प्रतिपदम् कुर्वीरन् रथन्तरसामैषागुम् सोमः स्यात् आयुरेवात्मन् दधते अथोपात्मानमेव विजहतो यन्ति सूर्यम् वा एतस्मात् वर्णम् कृत्वा अशरो वीर्यमपक्रामन्ति यस्य यूपो विरोहति त्वाष्ट्रम् बहुरूपमालभेत त्वष्टा वै रूपाणामीशे य एव रूपाणामीशे सोऽस्मिन् पशून् वीर्यम् यच्छति नास्मात् पशवो वीर्यमपक्रामन्ति आर्तिम् वा एते नियन्ति येषाम् दीक्षितानामग्निरुद्वायति यदा हवनीय उद्वायेत् यत्तम् मन्थेत् विच्छिन्द्यात् भ्रातृव्यमस्मै जनयेत् यदा हवनीय उद्वायेत् आग्नेभ्रादुद्धरेत् यदाग्नेभ्र उद्वायेत् गार्हपत्यादुद्धरेत् यद्गार्हपत्य उद्वायेत् अत एव पुनर्मन्थेत् अत्र वावस निलयते यत्र खलु वै निलीनमुत्तमम् पश्यन्ति फलेनमिच्छन्ति यस्माद्दारोरुद्वायेत् तस्यारणी कुर्यात् कृमुकमपि कुर्यात् एषा वा अग्नेः प्रिया तनूः यत्कृमुकः प्रिययैवैनम् तनुवा समर्थयति गार्हपत्यम् मन्थति गार्हपत्यो वा अग्नेर्योनिः स्वादेवैनं योनेर्जनयति नास्मै भ्रातृव्यम् जनयति यस्य सोम उपदस्येत् सुवर्णगम् हिरण्यम् द्वेधा विच्छिद्य वृजीषेऽन्यदा धूनुयात् धूयादन्यत् सोममेवाभिषुणोति सोमम् जुहोति सोमस्य वा अभिषूयमानस्य प्रिया तनूरुदक्रामत् तत्सुवर्णगम् हिरण्यमभवत्
यत्सुवर्णकम् हिरण्यम् कुर्वन्ति प्रिययैवैनम् तनुवा समर्थयन्ति यस्याक्रीतकम् सोममपहरेयुः क्रीणीयादेव सैव ततः प्रायश्चित्तिः यस्य क्रीतमपहरेयुः आधारागश्च फाल्गुनानि चाभिषृणुयात् गायत्रीयकम् सोममाहरत् तस्य योगुंशः परापतत् ताधारा अभवन् इन्द्रो वृत्रमहन् तस्य वल्कः परापतत् तानि फाल्गुनान्यभवन् पशवो वै फाल्गुनानि पशवः सोमो राजा यदा दारागश्च फाल्गुनानि चाभिषृणोति सोममेव राजानमभिषृणोति श्रुतेन प्रातः सवने श्रीणीयात् रध्रा मध्यन्दिने नीतमिश्रेण तृतीयसवने अग्निष्टोमः सोमस्यात्रदन्तरसामा य एव त्रिजो भृताः स्युः तयेनैयाजयेयुः एकाङ्गान् दक्षिणान् दद्यात्तेभ्य एव पुनः सोमम् क्रीणीयात् यज्ञेनैव तद्यज्ञमिच्छति सैव ततः प्रायश्चित्तिः सर्वाभ्यो वा एष देवताभ्यः सर्वेभ्यः पृष्ठेभ्यः आत्मानमागुरते यः सत्राय गुरते एतावान् खलु वै पुरुषः यावदस्य वित्तम् सर्ववेदसेन यजेत सर्वपृष्ठोऽस्य सोमस्यात् सर्वाभ्य एव देवताभ्यः सर्वेभ्यः पृष्ठेभ्य आत्मानन्निष्क्रियम्
प्रजा वै सत्रमास ततपस्तप्यमाना अजुक्वतीः देवा अवश्यम् च मसङ्घृतस्य पूर्णग्रस्वधा तमुपोदतिष्ठन्तमजुहवुः तेनार्धमास ऊर्जमवरुन्धत अस्मादर्धमासे देवा युज्यन्ते पितरो पश्यन् च वसङ्घृतस्य पूर्णग्रस्वधा तमुपोदतिष्ठन्तमजुहवुः तेन मास्योर्जमवरुन्धत तस्मान्मासि पितृभ्यः क्रियते मनुष्या अवश्यम् च वसङ्घृतस्य पूर्णग्रस्वधा तमुपोदतिष्ठन्तमजुहवुः तेन द्वयीमूर्जमवरुन्धत तस्माद्भिरह्नो मनुष्येभ्य उपक्रियते प्रातश्च सायम् च पशवो पश्यन् च मसङ्घृतस्य पूर्णग्रस्वधा तमुपोदतिष्ठन्तमजुहवुः तेन त्रयीमूर्जमवरुन्धत तस्मात्त्रिरह्नः पशवः प्रेरते आतः सङ्गमे सायम् असुरा अपश्यन् च वसङ्घृतस्य पूर्णग्रस्वधा तमुपोदतिष्ठन्तमजुहवुः तेन संवत्सर ऊर्जमवरुन्धत ते देवा अमन्यन्त अमीवा इदमभूवन् यद्वयग्रस्व इति तयेतानि चातुर्मास्यान्यपश्यन् तानि निरवपन् तैरेवैषान्तामूर्जमवृञ्जत ततो देवा अभवन् परासुराः यद्यजते यामेव देवा ऊर्जमवरुन्धत तान्तेनावरुन्धे यत्पितृभ्यः करोति यामेव पितर ऊर्जमवरुन्धत तान्तेनावरुन्धे यदा वसथेन्न गुंहरन्ति यामेव मनुष्या ऊर्जमवरुन्धत तान्तेनावरुन्धे यद्दक्षिणान् ददाति यामेव पशव ऊर्जमवरुन्धत तान्तेनावरुन्धे यच्चातुर्मास्यैर्यजते यामेवासुरा ऊर्जमवरुन्धत तान्तेनावरुन्धे भवत्यात्मना परास्य भ्रातव्यो भवति विराजो वा एषा विक्रान्तिः यच्चातुर्मास्यानि वैश्वदेवेनास्मिल्लोके प्रत्यतिष्ठते वरुणप्रघासैरन्तरिक्षे साकमेधैरमुष्मिल्लोके एष हत्वा वैतत्सर्वम् भवति य एवम् विद्वागश्चातुर्मास्यैर्यजते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय